श्रीगणेशाय नमः। अथ श्री महागणपति कवचम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वम् अवसानमगोचरं रक्तशुक्लप्रभामिश्रम् अतर्क्यं त्रैपुरं महः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलनं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दयासिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिम् एकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवचस्तोत्र महामन्त्रस्य श्रीमहेश्वर ऋषिः विराट् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसादसिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध
फलपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ॐ गं पातु मस्तकं देवो गणनाथो महाबलः। एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ॐ श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं बिरितिरिगणपति चैवावर वरवरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मम सर्वटङ्गं पातु श्रीमहागणपतये। वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानये द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षतु गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः। दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु हुं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मेन्द्रियमेधयोः। ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत्। सकृद्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रोऽमरावतीं लब्ध्वा पठनात् कवचस्य तु देवानाम् आधिपत्यं वै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारतनुते रुद्रोऽप्य अहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा। न देयं परशिष्येभ्यो
देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत् कवचं शीघ्रसिद्धिप्रदं भवेत् एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपां दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद्भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत् श्रीमहागणपति देवार्पणमस्तु। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये वन्दे गुरुपदद्वन्द्वम् अवसानमगोचरं रक्तशुक्लप्रभामिश्रम् अतर्क्यं त्रैपुरं महः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलनं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम् अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर इदानीं श्रोतुमिच्छामि
कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिम् एकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्री महेश्वर ऋषिः विराट छन्दः श्री महागणपतिर्देवता श्री महागणपति प्रसाद सिद्ध्यर्थे धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ॐ गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ॐ श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं बिरितिरिगणपति चैवावर वर वरद सर्वलोकं तथा पातु मूलाधार नियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मम सर्वटङ्गं पातु श्रीमहागणपतये। वह निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानये द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षतु गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः। दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु हुं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मेन्द्रियमेधयोः। ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत्। सकृद्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि
तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रोऽमरावतीं लब्ध्वा पठनात् कवचस्य तु देवानाम् आधिपत्यं वै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारतनुते रुद्रोऽप्य अहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च। अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च। यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशी पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत्कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत्कवचमज्ञात्वा यो जपेच्च गणाधिपां दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेद्भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः। सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्रीमहागणपति देवार्पणमस्तु। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वम् अवसानमगोचरं रक्तशुक्लप्रभामिश्रम् अतर्क्यं त्रैपुरं महः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलनं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार
मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः। गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर। इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिम् एकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्रीमहेश्वर ऋषिः विराट् छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसादसिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ॐ गं पातु मस्तकं देवो गणनाथो महाबलः। एकाक्षरो महामन्त्रो सर्वदेव नमस्कृतः। ॐ श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं विरितिर्गणपति चैवावर वरवरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मम सर्वटङ्गं पातु श्रीमहागणपतये। वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके। महागणपतिः पातु
सर्वशत्रुनिबर्हणः ह्रीं गं श्रीं वसमानै द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षतु गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु हुं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च हुं वक्रतुण्डाय हुं च पातु मेन्द्रियमेधयोः ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमासु समालभेत् सकृद्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यति न संशयः रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः इन्द्रोऽमरावतीं लब्ध्वा पठनात् कवचस्य तु देवानाम् आधिपत्यं वै तथा वाप महेश्वरी सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारतनुते रुद्रोऽप्य अहमेव न संशयः भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत्कवचं शीघ्रसिद्धिप्रदं भवेत् एतत्कवचमज्ञात्वा यो जपेच्च गणाधिपां दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात् ज्ञात्वा तु कवचं यो वै जपेद्भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत् श्रीमहागणपति देवार्पणमस्तु शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं
प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रियं गणपतिं दुर्गां वटुकं शिवमच्युतां ब्रह्माणं गिरिजां लक्ष्मीं वाणीं वन्दे विभूतये। वन्दे गुरुपदद्वन्द्वम् अवसानमगोचरं रक्तशुक्लप्रभामिश्रम् अतर्क्यं त्रैपुरं महः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलनं येन तस्मै श्रीगुरवे नमः। ॐ वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुरुद्रो महेश्वरः गुरुः सदाशिवः सर्वस्तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनायकाय। उमासुतं देववरप्रसादं हरस्य पुत्रं गणवृन्दसेव्यं सुरासुराणां परमं पवित्रं विनायकं शूरमहं प्रपद्ये। श्रीपार्वत्युवाच ॐ मन्नाथ जगतां नाथ मम प्रेरणकारण गणेशस्य तु यन्मन्त्रं श्रुतं देवमहेश्वर इदानीं श्रोतुमिच्छामि कवचं तस्य दुर्लभं तद्वदस्व दया सिन्धो कृपया मम शङ्कर। श्री ईश्वर उवाच शृणु देवि महाभागे गणेशकवचं परं यद्धृत्वा पठनात् सद्यो विघ्ननाशो भविष्यति। विष्णुना कथितं पुण्यं कवचं ब्रह्मणे मुदा पठित्वा कृतवान् सृष्टिम् एकभावः पितामहः। कवचस्यास्य देवस्य ऋषिर्देवो महेश्वरः छन्दो विराट देवता च गणेशो विघ्ननायकः। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ॐ अस्य श्री महागणपति कवच स्तोत्र महामन्त्रस्य श्रीमहेश्वर ऋषिः विराट छन्दः श्रीमहागणपतिर्देवता श्रीमहागणपतिप्रसाद सिद्ध्यर्थे धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ॐ गं पातु मस्तकं देवो गणनाथो महाबलः एकाक्षरो महामन्त्रो
सर्वदेव नमस्कृतः। ॐ श्रीं ह्रीं क्लीं मे च वदनं ग्लौं गं गणपतये हृदयं वरद वरद मे नाभिदेशं सर्वजनं मे वशमानय। वसुबीजाक्षरो मन्त्रो वह्निजायात्मकस्तथा सर्वाङ्गं मे सदा पातु सर्वदेव सुपूजितः। ह्रीं वीरितिर्गणपति चैवावर वरवरद सर्वलोकं तथा पातु मूलाधारनियतं मे वशमानय स्वाहा। षड्विंशत्यक्षरो मन्त्रो शीघ्रकालफलप्रदः पातु मां परितो देवः सर्वधर्मसमावृतां। ह्रीं गं ह्रीं मम सर्वटङ्गं पातु श्रीमहागणपतये। वह्निजायात्मको मन्त्रो द्वादशाक्षरसंयुतः राजद्वारे जले मध्ये शून्ये गेहे श्मशानके महागणपतिः पातु सर्वशत्रुनिबर्हणः। ह्रीं गं श्रीं वशमानये द्वयेन समाद्यतः दशाक्षरो महामन्त्रो सर्वकार्येषु रक्षतु। गं क्षिप्रप्रसादनाय नमोऽन्तश्च महामनुः दशाक्षरो मन्त्रराजो दशदिक्षु सदावतु। हुं वक्रतुण्डाय नमः पातु मां दुर्गमेषु च। हुं वक्रतुण्डाय हुं च पातु मेन्द्रियमेधयोः। ॐ ग्रं नमः पातु नित्यं वेदवर्णात्मको मनुः सर्वकार्येषु सर्वत्र पातु मां पार्वतीसुतः। इति ते कथितं भद्रे कवचं परमाद्भुतं पठित्वा धारयित्वा च सर्वमाशु समालभेत्। सकृद्वा यस्तु पठति कवचं देवदुर्लभं सर्वसिद्धियुतो भूत्वा देवतुल्यो भवेन्नरः। ब्रह्मास्त्रादीनि चास्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि चम्पकान्येव भविष्यति न संशयः। रामोऽपि कवचं धृत्वा जघानासु निशाचरान् धृत्वा तु कवचं लोके कुबेरोऽपि धनेश्वरः। इन्द्रोऽमरावतीं लब्ध्वा पठनात् कवचस्य तु देवानाम् आधिपत्यं वै तथा वाप महेश्वरी। सृष्टिं वितनुते ब्रह्मा स्थितिं वितनुते हरिः संहारतनुते रुद्रोऽप्य अहमेव न संशयः। भजेद्विलिरूपकवचं धारयेद्भक्तितः परं यं यं चिन्तयते लोके तं तं प्राप्नोति सर्वदा। गन्धर्वो गायते धीरः सर्वलोकवशङ्करः कामतुल्योऽपि नारीणां योगी योगपतिर्यथा। न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च। अप्रशिष्याय दुष्टाय कृतघ्नाय दुरात्मने भक्तिश्रद्धाविहीनाय परनिन्दापराय च।
यो ददाति निषिद्धेभ्यो कवचं परमाद्भुतं तस्य नश्यन्ति देवेशि पुत्रायुः कीर्तिसम्पदः। शिष्याय भक्तियुक्ताय गुरुभक्तिरताय च शान्ताय विष्णुभक्ताय शिवपूजापराय च देव्यर्चनपरायास्मै स्वजनाय महात्मने ददाति चेद्यत् कवचं शीघ्रसिद्धिप्रदं भवेत्। एतत् कवचमज्ञात्वा यो जपेच्च गणाधिपं दारिद्र्यं परमं लब्ध्वा सोचिरान् मृत्युमाप्नुयात्। ज्ञात्वा तु कवचं यो वै जपेद्भक्तिपुरःसरं जगान्ते कवचं दिव्यं पठेन्नित्यं नियन्त्रितः। सर्वान् कामान् समासाद्य गणेशस्य प्रियो भवेत्। श्रीमहागणपति देवार्पणमस्तु।